ओम लक्ष्मी दिव्यै नमः। आज आप एक ऐसा दिव्य स्त्रोत श्रवण करने वाले हैं जो आपके घर में धन आगमन का मार्ग खोल देगा, कर्ज से मुक्ति दिलाएगा। बहुत सारे लोग ऐसे होते हैं जिनका धन आगमन पूरी तरह बंद होता है, कर्ज बढ़ता ही रहता है, घर में रोग व्याधियां घर कर जाती हैं, दारिद्रता का निवास हो जाता है, मन अशांत होता है, कलह कलेश मची ही रहती है। ऐसी लोगों को श्री सूक्त का पाठ करना चाहिए और इस पाठ को श्रवण भी करना चाहिए। आज हमने इस दिव्य पाठ के 11 पाठ आपको श्रवण करने के लिए उपलब्ध कराए हैं। माता लक्ष्मी का, पराशक्ति का ध्यान करते हुए इन 11 पाठों को संपूर्ण श्रवण करिए, आपके जीवन में बदलाव देखने को मिलेगा। और यदि आप इस पाठ को करना शुरू कर देते हैं तो हर प्रकार की व्याधि, संकट, कलह कलेश से मुक्ति मिलेगी, कर्ज से मुक्ति मिलेगी, धन आगमन का मार्ग खुलेगा, रोग शांत होंगे और अपने आप ही बिगड़े कार्य बनने लगेंगे। चलिए सुनते हैं इस दिव्य पाठ को और माता लक्ष्मी का ध्यान करते हैं। सुनते रहिए। ओम हिरण्यवर्णां हरणीं सुवर्ण रजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं बिन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहवे धीरमा देवीं जुषतां कां सुस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपभवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यभरणे तपसोऽधिजातो वनस्पतिस्तवृक्षोऽतबिल्वः तस्य फलानि तपसानुदन्तु यायन्तरायाश्च बाह्यलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुरभूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निरनुद मे गृहा गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहोपभवे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वाशय मे कुले मातरं पद्ममालनीं आपः सृजन्तु स्नग्धानि चिकलितबस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्यस्वानविन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहम् सूक्तं पञ्चदशर्चं च श्रीकामः
सततं जपे। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह। तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहवे धीरमा देवीं जुषतां कां सुस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपभवे श्रियं चन्द्रां प्रभासां यथसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यभरणे तपसोऽधिजातो वनस्पतिस्तवृक्षोऽतबिल्वः तस्य फलानि तपसानुदन्तु यायन्तरायाश्च बाह्यलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुरभूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निरनुद मे गृहा गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहोपभवे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वाशय मे कुले मातरं पद्ममालनीं आपः सृजन्तु स्नग्धानि चिकलीतबस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्सु स्वानविन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहम् सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपे। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहवे धीरमा देवीं जुषतां कां सुस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपभवे श्रियं चन्द्रां प्रभासां यथसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यभरणे तपसोऽधिजातो वनस्पतिस्तवृक्षोऽतबिल्वः तस्य
फलानि तपसानुदन्तु यायन्तरायाश्च बाह्यलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुरभूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे चुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निरनुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपभवे श्रियम् मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वाशय मे कुले मातरं पद्ममालनीम् आपः सृजन्तु स्नग्धानि चिकलीतबस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनि यस्यां हिरण्यं प्रभूतं गावो दास्सु स्वानविन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहम् सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपे ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहवे श्रीरमा देवीं जुषतां कां सोस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपभवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यभरणे तपसोऽधिजातो वनस्पतिस्तवृक्षोतबिल्वः तस्य फलानि तपसानुदन्तु यायन्तरायाश्च बाह्यलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुरभूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे चुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निरनुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपभवे श्रियम् मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वाशय मे कुले मातरं पद्ममालनीम् आपः सृजन्तु स्नग्धानि चिकलीतबस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालनीं सूर्यां हिरण्मयीं
हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनि यस्यां हिरण्यं प्रभूतं गावो दास्सु स्वानविन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तं पञ्चदशर्चञ्च श्रीकामः सततं जपे ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्याम् हस्तिनादप्रमोदनीं श्रियं देवीमुपहवे धीरमा देवीं जुषतां कां सोऽस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपभवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यभरणे तपसोऽधिजातो वनस्पतिस्तवृक्षोतबिल्वः तस्य फलानि तपसानुदन्तु यायन्तरायाश्च बाह्यलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुरभूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निरनुद मे गृहा गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहोपभवे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वाशय मे कुले मातरं पद्ममालनीं आपः सृजन्तु स्नग्धानि चिकलीतबस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनि यस्यां हिरण्यं प्रभूतं गावो दास्सु स्वानविन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तं पञ्चदशर्चञ्च श्रीकामः सततं जपे ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहवे धीरमा देवीं जुषतां कां सोऽस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पदमे स्थितां पद्मवर्णां
वर्णाम् तामिहोपभवे श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यभरणे तपसोऽधिजातो वनस्पतिस्तवृक्षोऽतबिल्वः तस्य फलानि तपसानुदन्तु यायन्तरायाश्च बाह्यलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुरभूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निरनुद मे गृहा गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपभवे श्रियम् मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वाशय मे कुले मातरं पद्ममालनीम् आपः सृजन्तु स्नग्धानि चिकलीतबस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः महावः जातवेदो लक्ष्मीमनपगामनि यस्यां हिरण्यं प्रभूतं गावो दास्सु स्वानविन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपे ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्याम् हस्तिनादप्रमोदनीं श्रियं देवीमुपहवे धीरमा देवीं जुषतां कां सुस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपभवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यभरणे तपसोऽधिजातो वनस्पतिस्तवृक्षोऽतबिल्वः तस्य फलानि तपसानुदन्तु यायन्तरायाश्च बाह्यलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुरभूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निरनुद मे गृहा गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपभवे श्रियम् मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वाशय मे कुले मातरं
मातरं पद्ममालनीम् आपः सृजन्तु स्नग्धानि चिकलितबसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनि यस्यां हिरण्यं प्रभूतं गावो दास्सु स्वानविन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपे ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्याम् हस्तिनादप्रमोदनीं श्रियं देवीमुपहवे धीरमा देवीं जुषतां कां सुस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपभवे श्रियं चन्द्रां प्रभासां यथसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यभरणे तपसोऽधिजातो वनस्पतिस्तवृक्षोतबिल्वः तस्य फलानि तपसानुदन्तु यायन्तरायाश्च बाह्यलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुरभूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निरनुद मे गृहा गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहोपभवे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालनीम् आपः सृजन्तु स्नग्धानि चिकलितबसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनि यस्यां हिरण्यं प्रभूतं गावो दास्सु स्वानविन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपे ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनीं
यस्यां हिरण्यं बिन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहवे धीरमा देवीं जुषतां कां सुस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपभवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यभरणे तपसोऽधिजातो वनस्पतिस्तवृक्षोऽतबिल्वः तस्य फलानि तपसानुदन्तु यायन्तरायाश्च बाह्यलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुरभूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे चुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निरनुद मे गृहा गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपभवे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वाशय मे कुले मातरं पद्ममालनीम् आपः सृजन्तु स्नग्धानि चिकलीतबस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनि यस्यां हिरण्यं प्रभूतं गावो दास्योस्वानविन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहम् सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपे ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं बिन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहवे धीरमा देवीं जुषतां कां सुस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपभवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यभरणे तपसोऽधिजातो वनस्पतिस्तवृक्षोऽतबिल्वः तस्य फलानि तपसानुदन्तु यायन्तरायाश्च बाह्यलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुरभूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे चुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निरनुद मे
गृहा गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वाशय मे कुले मातरं पद्ममालनीम् आपः सृजन्तु स्नग्धानि चिकलीतबस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनि यस्यां हिरण्यं प्रभूतं गावो दास्वस्वानविन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपे ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्याम् हस्तिनादप्रमोदनीं श्रियं देवीमुपहवे धीरमा देवीं जुषतां कां सोऽस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपभवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यभरणे तपसोऽधिजातो वनस्पतिस्तवृक्षोतबिल्वः तस्य फलानि तपसानुदन्तु यायन्तरायाश्च बाह्यलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुरभूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निरनुद मे गृहा गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वाशय मे कुले मातरं पद्ममालनीम् आपः सृजन्तु स्नग्धानि चिकलीतबस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनि यस्यां हिरण्यं प्रभूतं गावो दास्वस्वानविन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं
सूक्तं पञ्चदशर्षं च श्रीकामः सततं जपे। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्।